यस्य कृपाकटाक्षाभ्यां शुभं सर्वं प्रवर्तते। दयाराशिं दयानन्दं वन्देऽहं सादरं मुदा। मङ्गलं दिशतु मे विनायको, मङ्गलं दिशतु मे सरस्वती, मङ्गलं दिशतु मे महेश्वरः, मङ्गलं दिशतु मे महेश्वरी। सर्वेभ्यः नमस्काराः। स्वामिनी मां प्रति संस्कृतभाषायां वक्तुम् अप्रार्थयत्, अतः किञ्चित् संस्कृतभाषायां वदामि। मया ज्ञातं यत् भवन्तः श्रीदक्षिणामूर्तिस्तोत्रस्य अध्ययनं कुर्वन्ति इति। तद् अभिधानविषये श्रीदक्षिणामूर्तिस्तोत्र इति नामविषये किञ्चित् चिन्तयामः। श्रीदक्षिणामूर्तिस्तोत्रम् इति ग्रन्थस्य अभिधानं नाम। तत्र नाम्नि एकः शब्दः स्तोत्रम्, तद्विषये किञ्चित् विचारयामः। स्तूयते अनेन इति स्तोत्रम् इति व्याख्या वर्तते स्तोत्रशब्दस्य। स्तोत्रमिति उक्ते किम्? येन श्लोकसमूहेन कश्चित् काचिद्वा स्तूयते प्रशस्यते इति स्तोत्रम्। स्तोत्रशब्दस्य अर्थः स्तुति प्रतिपादक श्लोकसमूहः। येन श्लोकसमुदायेन कस्यचित् देवस्य कस्याचित् देव्याः वा स्तुतिः क्रियते, सः श्लोकसमुदायः स्तोत्रम् इति उच्यते। स्तूयते अनेन इति स्तोत्रम्। स्तोत्रशब्दस्य षड्विधलक्षणं वर्तते। भवत्या उक्तं? ओके, वदामि। तद्विषये एकः श्लोकः वर्तते। नमस्कारस्तदाशिश्च सिद्धान्तोक्तिः पराक्रमः, विभूतिः प्रार्थना चेति षड्विधं स्तोत्रलक्षणम् इति एषः श्लोकः वर्तते। यत्र स्तोत्रस्य लक्षणानि दत्तानि, षड् लक्षणानि वर्तन्ते। स्तोत्रस्य षड् लक्षणानि वर्तन्ते। कानि तानि? प्रथम नमस्कारः। स्तोत्रमध्ये नमस्कारः शब्दतः अर्थतः वा क्रियते। तस्मै श्रीगुरुमूर्तये नम इदं नमस्कारः। तत्प्रणमामि सदा शिवलिङ्गं, तस्मै श्रीगुरवे नमः। श्रुतं वा? कुत्र वर्तते तस्मै श्रीगुरवे नमः? कुत्र आगच्छति? गुरुस्तोत्रे आगच्छति। तस्मै श्रीगुरवे नमः। स्तोत्रस्य एतत् प्रथमं लक्षणं, यत् स्तोत्रे देवता नमस्कारः क्रियते। प्रथमं लक्षणं नमस्कारः।
तदाशिः तदाशिः देवतायाः आशिः आशीर्वाद देवता आशीर्वादं ददाति इति भावः अपि स्तोत्रे प्रकटीक्रियते। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरोः आशीर्वादेन अज्ञानस्य निवृत्तिः भवति। सद्यः प्रसादिनी ललिता सहस्रनाम मध्ये आगच्छति। सद्यः प्रसादिनी सो देवतायाः आशीर्वाद रूपम आशीर्वाद दातृत्व रूपं प्रकटीक्रियते। एतद् द्वितीयं लक्षणं। प्रथमः नमस्कारः, प्रथमं लक्षणं नमस्कारः, द्वितीयं लक्षणं तु आशीः। तृतीयं लक्षणं सिद्धान्तोक्तिः। स्तोत्रे यद्यपि मुख्यं प्रयोजनं देवतायाः स्तुतिः एव, किन्तु स्तुतिं कुर्वाणः ग्रन्थकारः स्वस्य सिद्धान्तस्य अपि प्रतिपादनं करोति। यथा ललिता सहस्रनाम मध्ये आगच्छति, मिथ्या जगदधिष्ठाना। श्रुतं वा? मिथ्या जगदधिष्ठाना एषः वेदांत सिद्धान्तः। परमात्मा चैतन्य स्वरूपा देवी मिथ्या जगतः अधिष्ठान रूपा भवति। एषः वेदांत सिद्धान्तः अपि स्तोत्रे प्रतिपाद्यते। तत्त्वज्ञानात् परं नास्ति। कुत्र आगच्छति? तत्त्वज्ञानात् परं नास्ति। गुरुस्तोत्रे आगच्छति, तत्त्वज्ञानात् परं नास्ति तस्मै श्री गुरवे नमः। सो तत्त्वज्ञानात् परं नास्ति इति एषः अस्माकं वेदान्तिनां सिद्धान्तः। सः सिद्धान्तः अपि स्तोत्रे प्रतिपाद्यते। अतः तृतीयं लक्षणं किं? सिद्धान्तोक्तिः। चतुर्थं लक्षणं पराक्रमः, शौर्यं, देवतायाः शौर्यं। चण्डमुण्ड असुरनिषूदिनी ललिता देवी असुराणां संहारं करोति इति तस्याः पराक्रमः। पराक्रमस्य वर्णनम् अपि भवति। पराक्रमशब्दः वर्तते तेलुगु भाषा? हाँ, पराक्रमः। पराक्रमं जानाति? हाँ, भवता अपि पराक्रमं कृतम् अद्य आगमनेन। मया अपि पराक्रमं कृतं संस्कृतभाषायां वदनयत्नेन। पराक्रमः चतुर्थं लक्षणं। पंचमं लक्षणं तु विभूतिः। सा देवी सर्वमयी, सर्वजगत्कर्त्री इत्यादिकं देव्याः देवतायाः वा विभूतिः प्रदर्श्यते स्तोत्रमध्ये। का विभूतिः? यथा दशमे अध्याये भगवद्गीतायां भगवतः विभूतिः अहमेव स्थावराणां हिमालयः स्रोतसामसि अस्मि जाह्नवी, यथा विभूतिः प्रदर्श्यते तथा स्तोत्रमध्ये अपि देवतायाः विभूतिः प्रदर्श्यते। एतत् पंचमं लक्षणं। षष्ठं लक्षणं स्तोत्रस्य भवति प्रार्थना। स्तोत्रमध्ये प्रार्थना वर्तते। ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती, प्रार्थना वर्तते। भयापहा, ओ देवी, हे देवी भवती भयापहा, अतः मां भयम् अपाकुरु इति प्रार्थना अपि सूच्यते। एतादृशरीत्या स्तोत्रस्य षड्विधं लक्षणं भवति। अतः स्तोत्रं षड्विधलक्षणं, षड्विधं स्तोत्रलक्षणं। दक्षिणामूर्ति स्तोत्रमपि एकं स्तोत्रं।
अत्र कस्य स्तुतिः क्रियते? श्रीदक्षिणामूर्तेः स्तुतिः क्रियते। श्रीदक्षिणामूर्तिस्तोत्र इति अस्य विग्रहः किं? विग्रहः कः? श्रीदक्षिणामूर्तेः स्तोत्रं श्रीदक्षिणामूर्तिस्तोत्रं, श्रीदक्षिणामूर्तिविषयकस्तोत्रं श्रीदक्षिणामूर्तिस्तोत्रम्। दक्षिणामूर्ति कः? भगवान् शिवः एव यदा आचार्यरूपेण अभिव्यक्तः भवति तदा तस्य नाम श्रीदक्षिणामूर्तिः इति। कथं सः दक्षिणामूर्तिः इति उच्यते? एतत् स्वामिन्या एव उक्तं स्यात्, तथापि वदामि, संस्कृतभाषायां वदामि। तया तेलुगुभाषायाम् उक्तं स्यात्, किन्तु अहं संस्कृतभाषायां वदामि। दक्षिणाभिमुखा मूर्तिः यस्य सः दक्षिणामूर्तिः। यस्य मूर्तिः रूपं देहः दक्षिणदिशाम् अभिमुखी भवति सः देवः दक्षिणामूर्तिः इति उच्यते। यस्य मूर्तिः रूपं दक्षिणाभिमुखा भवति, दक्षिणदिशां प्रति अभिमुखी भवति, सः देवः दक्षिणामूर्तिः इति उच्यते। तस्य महत्त्वं किम्? दक्षिणादिशि तस्य मूर्तिः वर्तते, दक्षिणाभिमुखा मूर्तिः वर्तते, तस्य एतेन किं सूचितं? दक्षिणदिशा मृत्योः दिशा इति उच्यते। संसार, मृत्युः संसारस्य सूचकम्। यदा दक्षिणामूर्तिः दक्षिणदिशां प्रति अभिमुखी भवति तदा शिष्याः कां दिशाम् अभिमुखी भवन्ति? शिष्याः उत्तरदिशाम् अभिमुखी भवन्ति। उत्तरदिशा तु मोक्षस्य सूचिका। शिष्याः मोक्षाभिमुखाः मुमुक्षवः सन्तः गुरोः सकाशं तिष्ठन्ति इति एतत् सूचितं दक्षिणामूर्तिः इति शब्देन। अन्यदपि सूचनं भवति तत्र। तत्तु दक्षिणदिशा मृत्योः सूचिका, निर्देशिका। दक्षिणामूर्ति भगवान् दक्षिणदिशाम् अभिमुखी भवन् तिष्ठति। तेन सूच्यते यत् दक्षिणामूर्ति भगवान् कालस्य अपि कालः, मृत्योः न बिभेति, मृत्युः एव तस्मात् बिभेति। तेन सूच्यते दक्षिणामूर्ति भगवता, यदि त्वमपि मद्रीत्या आत्मज्ञानं प्राप्नोति तदा त्वमपि मृत्युं प्रति अभिमुखी भवति। समाह्वानं कुर्यात् भवान्, मृत्योः भयम् अपगच्छति यदि आत्मज्ञानं प्राप्नोति प्राप्नोति भवान्। एतदपि सूच्यते दक्षिणामूर्ति इति संज्ञया। दक्षिणामूर्तिः दक्षिणाभिमुखा मूर्तिः यस्य सः दक्षिणामूर्तिः। अन्यः अपि अर्थः वर्तते। दक्षिणः च असौ अमूर्तिः च। दक्षिण इति अस्य अर्थः कार्यदक्षः, कुशलः, निपुणः। ईश्वरः सृष्टिस्थितिलयसंहारे कुशलः निपुणः भवति, अतः सः दक्षिणः। तथापि स्वरूपतः अमूर्तिः, रूपहीनः, निर्विशेषः एव इति एषः अर्थः अपि दक्षिणामूर्ति इति शब्देन सूच्यते। सः दक्षिणः, सृष्ट्यादौ कुशलः, स्वरूपतः अमूर्तिः
इति दक्षिणश्च असौ अमूर्तिः च दक्षिणामूर्तिः इति समासविग्रहः अपि भवति। श्री दक्षिणामूर्ति इति अस्य को अर्थः? श्री शब्द भवता श्रुतं, भवद्भिः श्रुतं। श्री इति अस्य प्रसिद्ध अर्थः लक्ष्मी, किन्तु लक्ष्मीः एव अर्थः न। सरस्वती अपि श्री शब्देन उच्यते, विभूति अपि श्री शब्देन उच्यते, ज्ञानमपि श्री शब्देन उच्यते। श्री शब्दस्य बहवः अर्थाः सन्ति। वयं तु एकम् अर्थमेव जानीमः, किन्तु बहवः अर्थाः सन्ति। अतः अत्र श्री शब्देन विभूति इति अपि अर्थः आदातुं शक्यते। श्री दक्षिणामूर्ति इति अस्य श्रीयुतः विभूतियुतः दक्षिणामूर्ति श्री दक्षिणामूर्ति। श्री दक्षिणामूर्ति स्तोत्रम् इति अस्य अर्थः विभूतियुक्त दक्षिणामूर्ति विषयक स्तोत्रम श्री दक्षिणामूर्ति स्तोत्रम। कालः वर्तते, समयः वर्तते, अधिकं वदामि वा? समयः नास्ति? सा वदति समयः नास्ति। समयः नास्ति? अस्ति। स्तोत्र पठनस्य विशेषतः एतस्य स्तोत्रस्य पठनस्य किं माहात्म्यं, किं महत्त्वं वर्तते स्तोत्र पठनस्य? प्रथमं माहात्म्यं तु स्तोत्र पठनम् एकविधा पूजा इति शास्त्रेषु उच्यते। त्रिविधा पूजा वर्तते। कायिकपूजा या देवालयेषु क्रियते, भवतां गृहे अपि क्रियते। कायिकपूजा, पुष्पं समर्पयामि, कर्पूरनीराजनं समर्पयामि, नैवेद्यं निवेदयामि इत्यादिकं षोडशोपचारैः पञ्चोपचारैः वा या क्रियते सा कायिकपूजा। सा तु अतीव प्रसिद्धा। द्वितीया पूजा वाचिकपूजा, वाचा क्रियते। स्तोत्रपठनं वाचिकपूजा भवति। पूजया पुण्यं प्राप्यते। यथा कायिकपूजया पुण्यं प्राप्यते तथा वाचिकपूजया अपि पुण्यं प्राप्यते। तृतीया पूजा तु मानसपूजा, ध्यानम्, उपासनम्। अत्र स्तोत्रपठनं वाचिकपूजा। यतः स्तोत्रपठनं वाचिकपूजा रूपं भवति, अतः स्तोत्रपठनेन पुण्यम्, आध्यात्मिकपुण्यं प्राप्यते, यत् ईश्वरानुग्रहः इति अपि उच्यते। स्तोत्रपठनेन ईश्वरानुग्रहस्य प्राप्तिः भवति। ईश्वरानुग्रह प्राप्त्या किं भवति? ईश्वरानुग्रह प्राप्त्या चित्तशुद्धिः भवति, चित्तनैश्चल्यं भवति, गुरुप्राप्तिः भवति, यथार्थ उपदेशग्रहणं भवति। अतः स्तोत्रपठनेन अस्माकम् आध्यात्मिकोन्नतिः भवति। एतत् प्रथमं महत्त्वम्। ईश्वर कृपा प्राप्यते, ईश्वर अनुग्रहः प्राप्यते। द्वितीयं महत्त्वं किम्? अत्र दक्षिणामूर्तिस्तोत्रे दक्षिणामूर्तिः गुरुरूपेण प्रदर्श्यते। गुरुः च दक्षिणामूर्तिरूपेण प्रदर्श्यते। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने, भवता पठितं? गुरुः एव दक्षिणामूर्तिः, दक्षिणामूर्तिः एव गुरुः। एतत् अत्र प्रतिपादितम्। अतः
एतस्य स्तोत्रस्य पठनेन गुरोः कृपा अपि लभ्यते। न केवलम् ईश्वरस्य कृपा भवति, गुरोः कृपा अपि भवति। एतद् द्वितीयं महत्त्वं। तृतीयं महत्त्वं तु एतद् दक्षिणामूर्तिस्तोत्रं न केवलं साधारणं स्तोत्रम्, अत्र वेदान्तसिद्धान्तः गहनतया, अतीव गहनतया प्रतिपादितः। अतः श्लोकस्य पठनेन अर्थग्रहणेन शास्त्रस्य कृपा अपि प्राप्यते। पठनेन अर्थग्रहणेन शास्त्रकृपा अपि भवति। अतः एतस्य स्तोत्रस्य महत्त्वं किम्? ईश्वरकृपा लभ्यते, गुरुकृपा लभ्यते, शास्त्रकृपा लभ्यते। तदनन्तरम् आत्मकृपा अपि ईश्वरकृपया गुरुकृपया लभ्यते। अतः चतुर्विधा कृपाप्राप्तिः अनुग्रहप्राप्तिः भवति एतस्य स्तोत्रस्य शब्दपठनेन अर्थग्रहणेन च। अतः अस्माभिः एतस्य स्तोत्रस्य पठनं यथासम्भवं पुनः पुनः कर्तव्यम्। एतस्य स्तोत्रस्य अर्थग्रहणं सम्यक्तया कर्तव्यम्। एतेन भवतां चतुर्विधा कृपा भविष्यति। तेन भवतां मोक्षप्राप्तिः भविष्यति। सर्वेभ्यः मोक्षप्राप्तिः भूयात् इति प्रार्थनां कृत्वा अहं विरमामि। ओम तत्सत्। अत्यंत सन्तोषः स्वामिनः उपदेशः दक्षिणामूर्ति अनन्तरं माहात्म्यं विषये वा अत्यंत सुलभतया सर्वैः ज्ञातुं शक्यते इति मम बहु सन्तोषः भवति। इदानीं श्लोकस्य पदपद एकैकस्य पदस्य अर्थः स्वामी बहु अत्यंत सुलभतया अत्यंत मधुरभाषा संस्कृतभाषा माध्यमेन अस्माकं सर्वे इदानीं सर्वे अपि बहु इच्छन्ति किल इदानीं संस्कृतभाषा बहु सम्यक् अस्ति स्वामीजी। थैंक यू। Same I will translate and tomorrow explain some of the points I have given. If not any points are not given, రేపు ఏమైనా చెప్పని ఉంటే నేను చెప్తాను కొన్ని కొన్ని విషయాలు. Okay? Some people might have thought English would have been better. అట్లా లేదు స్వామి. Everybody is happy. They are smiling. Yes. एकवारं कृतमेव अन्य पुनः उपन्यासं दत्तवन्तः किल पुनः